ॐ श्रीगणेशाय नमः। श्रीहनुमते नमः। श्रीहनुमानस्तोत्रम्। भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम्। सुदीर्घबाहुलोचने पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुग्ममास्थितौ कृतौ हि कौसलाधिपौ कपीशराजसन्निधौ विदेहजेश लक्ष्मणौ समे शिवं करोत्वरम्। सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाहा कपीशनाथ सेवकं समस्तनीतिमार्गगं प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसख्यमाकरोत् स्वकार्यसाधकः प्रभुः। प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनासकृत् विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातु दत्तकम्। नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटिकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकं रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं। नभस्वदात्मजेन भास्वता त्वया कृता महासहायता यया द्वयोर्हितं हृभूत्स्वकृत् सुकण्ठ आपतारकां रघुत्तमो विदेहजां निपात्य बालिनं प्रभुस्ततो दशाननं खलम्। इमं स्तवं कुजेह्नि यः पठे सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः। प्लवक्षराजसत्कृपा कटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्यनुस्विह। भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम्। सुदीर्घबाहुलोचने पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुग्ममास्थितौ कृतौ हि कौसलाधिपौ कपीशराजसन्निधौ विदेहजेश लक्ष्मणौ समे शिवं करोत्वरम्। सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाहा कपीशनाथ सेवकं समस्तनीतिमार्गगं प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसख्यमाकरोत् स्वकार्यसाधकः प्रभुः। प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनासकृत् विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातु दत्तकम्। नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटिकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकं। रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं। दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकं। विदेहजातिशोकतापहारिणं प्रहारिणं। सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं। नभस्वदात्मजेन भास्वता त्वया कृता महासहायता यया द्वयोर्हितं हृभूत्स्वकृत्। सुकण्ठ आपतारकां रघुत्तमो विदेहजां निपात्य बालिनं प्रभुस्ततो दशाननं खलम्। इमं स्तवं कुजेह्नि यः पठे सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः। प्लवक्षराजसत्कृपा कटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्यनुस्विह। भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं। सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम्। सुदीर्घबाहुलोचने पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुग्ममास्थितौ। कृतौ हि कौसलाधिपौ कपीशराजसन्निधौ विदेहजेश लक्ष्मणौ समे शिवं करोत्वरम्। सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथ सेवकं समस्तनीतिमार्गगं। प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसख्यमाकरोत् स्वकार्यसाधकः प्रभुः। प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनासकृत्। विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातु धत्तकम्। नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटिकुण्डलान्वितं। सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकं। रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं। दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकं। विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं। नभस्वदात्मजेन भास्वता त्वया कृता महासहायता यया द्वयोर्हितं हृभूत्स्वकृत्। सुकण्ठ आपतारकां रघुत्तमो विदेहजां निपात्य बालिनं प्रभुस्ततो दशाननं खलम्। इमं स्तवं कुजेह्नि यः पठे सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः। प्लवक्षराजसत्कृपा कटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्यनुस्विह। भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं। सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम्। सुदीर्घबाहुलोचने पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुग्ममास्थितौ। कृतौ हि कौसलाधिपौ कपीशराजसन्निधौ विदेहजेश लक्ष्मणौ समे शिवं करोत्वरम्। सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथ सेवकं समस्तनीतिमार्गगं। प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः। कपीन्द्रसख्यमाकरोत् स्वकार्यसाधकः प्रभुः। प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनासकृत्। विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातु दत्तकम्। नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटिकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्ष्यपक्ष्यराक्षसेन्द्र सर्ववंशनाशकं रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिका प्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं। नभस्वदात्मजेन भास्वता त्वया कृता महासहायता यया द्वयोर्हितं हृभूत्स्वकृत्। सुकण्ठ आपतारकां रघुत्तमो विदेहजां निपात्य बालिनं प्रभुस्ततो दशाननं खलम्। इमं स्तवं कुजेह्नि यः पठे सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः। प्लवक्षराजसत्कृपा कटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्यनुस्विह। भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्ष्यपक्ष्यबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम्। सुदीर्घबाहुलोचने पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुग्ममास्थितौ। कृतौ हि कौसलाधिपौ कपीशराजसन्निधौ विदेहजेश लक्ष्मणौ समे शिवं करोत्वरम्। सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथ सेवकं समस्तनीतिमार्गगं। प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसख्यमाकरोत् स्वकार्यसाधकः प्रभुः। प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनासकृत्। विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातु दत्तकम्। नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटिकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्ष्यपक्ष्यराक्षसेन्द्र सर्ववंशनाशकं रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिका प्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं। नभस्वदात्मजेन भास्वता त्वया कृता महासहायता यया द्वयोर्हितं हृभूत्स्वकृत्। सुकण्ठ आपतारकां रघुत्तमो विदेहजां निपात्य बालिनं प्रभुस्ततो दशाननं खलम्। इमं स्तवं कुजेह्नि यः पठे सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः। प्लवक्षराजसत्कृपा कटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्यनुस्विह। भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं। सुकण्ठकार्यसाधकं विपक्ष्यपक्ष्यबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम्। सुदीर्घबाहुलोचने पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजान् सयुग्ममास्थितौ। कृतौ हि कौसलाधिपौ कपीशराजसन्निधौ विदेहजेश लक्ष्मणौ समे शिवं करोत्वरम्। सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथ सेवकं समस्तनीतिमार्गगम्। प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसख्यमाकरो स्वकार्यसाधकः प्रभुः। प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनासकृत्। विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातु दत्तकम्। नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटिकुण्डलान्वितं। सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्ष्यपक्ष्यराक्षसेन्द्र सर्ववंशनाशकं। रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकम्। विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं। नभस्वदात्मजेन भास्वता त्वया कृता महासहायता यया द्वयोर्हितं हृभूत्स्वकृत्। सुकण्ठ आपतारकां रघुत्तमो विदेहजां निपात्य बालिनं प्रभुस्ततो दशाननं खलम्। इमं स्तवं कुजेह्नि यः पठे सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः। प्लवक्षराजसत्कृपाकटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्युनुस्विह। भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं। सुकण्ठकार्यसाधकं विपक्ष्यपक्ष्यबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम्। सुदीर्घबाहुलोचने पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजान् सयुग्ममास्थितौ। कृतौ हि कौसलाधिपौ कपीशराजसन्निधौ विदेहजेश लक्ष्मणौ समे शिवं करोत्वरम्। सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथ सेवकं समस्तनीतिमार्गगम्। प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसख्यमाकरो स्वकार्यसाधकः प्रभुः। प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनासकृत्। विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातु दत्तकम्। नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटिकुण्डलान्वितं। सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्ष्यपक्ष्यराक्षसेन्द्र सर्ववंशनाशकं। रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकम्। विदेहजातिशोकतापहारिणं प्रहारिणं। सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं। नभस्वदात्मजेन भास्वता त्वया कृता महासहायता यया द्वयोर्हितं हृभूत्स्वकृत्। सुकण्ठ आपतारकां रघुत्तमो विदेहजां निपात्य बालिनं प्रभुस्ततो दशाननं खलम्। इमं स्तवं कुजेह्नि यः पठे सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः। प्लवक्षराजसत्कृपा कटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्युनुस्विह। भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं। सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम्। सुदीर्घबाहुलोचने पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजांसयुग्ममास्थितौ। कृतौ हि कौसलाधिपौ कपीशराजसन्निधौ विदेहजेश लक्ष्मणौ समे शिवं करोत्वरम्। सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमाः कपीशनाथ सेवकं समस्तनीतिमार्गगं। प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसख्यमाकरोत् स्वकार्यसाधकः प्रभुः। प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनासकृत्। विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातु धत्तकम्। नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटिकुण्डलान्वितं। सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकं। रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकं। विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणं। नभस्वदात्मजेन भास्वता त्वया कृता महासहायता यया द्वयोर्हितं हृभूत्स्वकृत्। सुकण्ठ आपतारकां रघुत्तमो विदेहजां निपात्य बालिनं प्रभुस्ततो दशाननं खलम्। इमं स्तवं कुजेह्नि यः पठे सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः। प्लवक्षराजसत्कृपा कटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्युनुस्विह। नेत्राङ्गनन्दधरणी वत्सरे नङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम्। ॐ हं हनुमते नमः।